संप्रति सांस्कृतिक कथायां कर्तुं द्वितीय कक्षे पिटिकर सद्धानंद सामने छात्रान् आवेदयामि अहम्। सर्वेषां गुरूणां प्रवचित गृहस्थ मम मित्र छात्राणां च अवकाशम् अनुज्ञाम् आयाचनं करोमि अहम् अत्र। मम कथा मातृका मम मातृः एतां सम्यक् शृण्वन्तु। मम मातृभूमि भारतीय समुद्रमध्ये सुप्रसिद्धि, तस्मात् तत् भारतीय मुक्ताफलम् इति व्यवह्रियते। जगतः सर्वत्र रमणीयं द्वीपम् इति। पुराणे लङ्का ताम्रपर्णी सिंहले इत्यादिना नाम्ना अपि तां विश्रुतमस्ति। लङ्कायाम् उत्तरदिशायां यापन नाम अर्धद्वीपम् अस्ति। तत्र पुरा विरार नाम नरेन्द्रः प्रतिवसति। सः 24 वर्षाः अस्मिन् अर्धद्वीपे राज्यमकरोत्। द्रविडः अपि तेन साधारेण धर्मेण राज्यं कृतमिति कथ्यते। अस्मिन् काले दक्षिणदिशायां काकवर्णस्य नाम सिंहलदेशीय राजा राज्यभारं कृतवान्। तस्य भार्या बिहारमहादेवी आसीत्। तेषां दिश्य ग्रामिणी नाम पुत्रौ स्थितवन्तौ। तेषु ज्येष्ठा ग्रामिणी नाम। पश्चात्काले सा बिहार नाम द्रविडराज्ञां सार्धं सङ्ग्रामं कृत्वा लङ्काद्वीपम् एकच्छत्रमकरोत्। अस्मिन् देशे सिंहल, द्रविड, मुस्लिम, बर्ग नाम जातयः अस्ति। ते बौद्ध, हिन्दु, मुस्लिम आदि विविधागमेषु अनुगामिकाः भवन्ति। तेषु बौद्ध